च मे तपच्च मरुदच्च मे मृदं च मे अहोरात्र्योर्वृष्ट्या बृहद्दरं धरे च मे यज्ञेन कल्पेताम् गर्भाच्च मे भद्राच्च मे त्रिविच्च मे त्रयिवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योगे च मे वैष्णवाच्च मे वैष्णोगे च उक्षा च मे वदा च वर्णवच्च मे मेघच्च मे ऋड्वाच्च मे धेनुश्च महागुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चतुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकाच मे धृतश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मगेकविगुंजतिश्च मे त्रयोविगुंजतिश्च मे पञ्चविगुंजतिश्च मे सप्तविगुंजतिश्च मे नवविगुंजतिश्च मगेकत्रिगुंजश्च मे त्रयत्रिगुंजश्च मे तदस्तश्च मे टौ च मे द्वादश च मे षोडश च मे विगुंजतिश्च मे चतुर्विगुंजतिश्च मे विगुंजतिश्च मे द्वात्रिगुंजश्च मे चतुर्विगुंजश्च मे चत्वारिगुंजश्च मे चतुश्चत्वारिगुंजश्च मे चत्वारिगुंजश्च मे वाजश्च प्रसवश्च विजश्च क्रतुश्च सुभश्च भो बाजो व्यस्तिगस्यान्द्यागनस्य दश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राष्टसहस्रपाद तभोमिन् विश्वतो वृत्मा अत्यतिष्ठद्दशाङ्गुलम् पुरुषे वेदकं सर्वम् यद्भूतं यच्च भव्यम् उदावृतत्पत्तेदानः यतन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागस्य पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यावृतं दिवे त्रिपादोऽर्धबुधे पुरुषः पादोऽस्येकापभात् पुनः तथो विश्वन्विक्रामद रातनानसने अभि तस्मात् विराट जायत विराजो अतिपूर्णः जातो अत्यरिज्यता पश्चात्तो विमतो पुरः यत्पुरुषेण कविषा देवा यज्ञमतन्वता वसन्तो अस्यासीराज्यम् ग्रीष्मयद्वत्सरद्दभिः सप्तास्यादन्वहृदयः त्रिसप्तसमितकृताः देवागत्यज्ञम् तन्वानाः अभग्नन् वरुणम् वसुम्